सत्यं वदिष्यामि अन्नामधु तद्भक्तारमधु अवर्भाः अवर्भक्तारमः ॐ शान्तिः तन्नो मित्रः शुभरुणः तन्नो वासुदेवः तन्मयं बृहस्पतिः तन्नो विष्णुरुद्रमः नमो ब्रह्मणे नमस्ते भाजो त्वामेव प्रक्षे शुभ्रह्मादि त्वामेव प्रक्षे शुभ्रह्मावादिनं तदमवादिनं सत्यमवादिनं संभावीर तद्भक्तारभावीर आभिर्माः आभिः भक्तारः ॐ शान्तिः सहनावतु सहनौभुनक्तु तदाधीर्यं करभामहे तेजस्ति भामहे नमस्तु भामित्रिधारैः ॐ शान्तिः नमो भाषेयातो विभायाधारविभा नरसे वाचे नमो भाषे नमः वासस्पदये नमर्षुभ्या मन्दगतोभ्या मन्थवदोभ्या भामादशया मन्दगता मन्दवदयः पराधर्मा हविषेः मन्दगता मन्दवदयः पराधर्मा ऐषदेवी भासवत्यासकं शिवावदत्ताः दुष्टाः धर्मभ्या सर्वमेत्र सर्वपृथिवी सर्वविश्व धर्मदुः सर्वचन्द्रस्य सूर्यस्य सर्वब्रह्मप्रसादे भूरम्पदेशे पुरहम्पदेशे तेजोपदेशे जतोपदेशे तपोपदेशे ब्रह्मोपदेशे सत्यमुपदेशे दस्माः कविभवस्तरण उभस्तरं हे प्रसादे भूमा भूजा शुभस्तरं हंसादे भूमा भूजा शुक्तामहाभवमिभ्यो मधुमदेश्ये मधुधनेश्ये मधुभक्षामि मधुमदेश्यामि मधुमदेभ्यः वासवत्यागं शुश्रूषेण्याः नरेस्तेः सिंहादेव अवन्तु शोभायै विश्वमन्भ शान्तिः तद्धन्यारातधीमः भालुभिज्ञाय भालुभिज्ञपदये देवीः स्वस्तिनस्तनः शस्त्रभाभेभ्यः भूर्भन्धकारदेवसं सन्नाहस्तश्रुतेः सन्धतस्पृधे ॐ शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्षसहस्रभार शभूमिन् विश्वभावत्ताः आद्यदत्तत्साफलं पुरुषैवेदं सर्वाः यद्धूरव्यशभुव्यः युहामृदत्तशेषाः यदन्नः दियोषधि वेदावानस्य विभाः अजाध्यायागस्तपुरुषः आदोहास्य विश्वाभुभानि विवादस्यामृतन्धिः विवाधूतरीपुरुषः आदोहास्येषाभात्मनः तदा विश्वभ्यक्रामद साधनाशिने हरि तस्माः विराजदायवा विराजुहरिपुरुषः तदा दोहत्यरक्षदा भस्साधवमृतबलः यत्पुरुषेण अभिषाः देवाय घ्नमदन्वदः वसन्ताः स्याश्रीराज्ञोः श्रीष्मयः सन्ताशासंहितयः त्रिसप्तासविरक्ताः देवाय यज्ञं संभानाः अवध्वं पुरुषं पश तन्यज्ञं प्रयुक्तावशन्न पुरुषं धारमकृतः तेन देवाः दयन्तः सात्यावशेक्षते दस्माः जिज्ञासर्वतः संवृतं मृतवाक्यम् असगस्ताशक्रेवायुजान आरण्यां ग्राम्यास्ये दस्माः जिज्ञासर्वतः स्वाहा
मध्याग्निश्रोत्रोऽजायत चन्द्रमामसोऽजातः षर्ष सूर्योऽजायत वायुन्द्रस्याग्निस्य प्राणाद्वायुरजायत आप्याः सीमन्तरिक्षं श्रीविघ्नाय समवर्तः भद्भ्याभ्यर्पिः तद्वाहार तदा लोभाहं कल्पयन् ये धावनेनं पुरुषं महान्तः आदित्यवर्णं शमदस्तभारे सर्वाणि लोभानि विदीर्घधीरः आमानि कृत्वादिवृद्धास्तेः धादापुरत्सायपदाचकारा चक्रप्रविन्धां सहस्रः तमेवं भित्त्वा हृदयोपधि आन्यत्पन्था अयनाय विद्यते यज्ञेन यज्ञाय वन्ददेवाः तानि कल्पानि पृथवान्यासन् ते हनामभिमानश्वन्ते यत्र पूर्वे सात्याः सन्ति देवाः अभ्यस्सम्भवतपृथवीरसाः स्यः विश्वकर्मणः समवर्तधानि तद्विष्णोः विदधद्भूपमेले तत्पुरुषस्य विश्वमायामभक्तेय वेदाधनेनं गुरुं महान्तम् आदित्यवर्णं स्मरत्प्रस्तात् तमेवं विद्वा हृदयोपदे नान्यपन्थादित्यजनाय तदा वजस्पति गर्भे हन्दः तदा जमानुभूताय तस्य विधामनिषां धियों हरिजेनां वदविष्यन्ति वेदः योगितेभ्यः वरे पूर्वोजो देवेभ्यो जातः नमो विराय ब्राह्मणे इदं ब्राह्मणं जनजन्दः देवाः ज्ञानप्रदन्न यद्देवं नामो विद्यात् तस्य देवाः दीप्तले लक्ष्मी सर्वज्ञोः गौरास्ते वास्ते नक्षत्राणि रूपं अश्विनौजा वृत्तं मनीषा కింద ఉండే లైట్ అయిపోయి ఓం జగవద్ధామరీం సువర్ణత్వశ్రాం చంద్రాం గమహి లక్ష్మీషాదవేదో భగావః ప్రజాపతివేదో లక్ష్మీవల్లగామినేః యస్యాంధ్రన్యమిదే కామసుభాః అశ్వగోపాలవద్యామశ్వినాథత్వూనే మావటవలనమ हिरण्यवर्णावरीं सुवर्णरजस्वां चन्द्रां लक्ष्मी वदन्ति भक्तां धर्मयन्ते धर्मेश्वरामत्वबद्धां स्वामिवद्वेश्यं चन्द्रां प्रभासां सुधान्तिं लोके देवदत्तां भावां तामस्मीं शमनं प्रदत्ते कश्मीर्मेण स्वाम्बापने அது போதும் விட்டுருங்க இல்லைன்னா आंसोस्तारन्हप्रहारा मात्रां विलब्धें भूतां भक्तेन्द्रियं तत्मेश्वरामत्वबन्धा स्वामिवद्वेश्यं तां भासां यं लोके देवदत्तां भारा ಇಲ್ಲ ಸ್ವಾಮಿ ಇಲ್ಲ ಸ್ವಾಮಿ ಇಲ್ಲ ಇಲ್ಲ आदित्यवर्णेश्वरो वनस्पति रक्षोदुर्वः राजभाजात्तराजात्तराजात्तराज्ञाः लक्ष्मीः भैरवादिवहरकीर्तिशुनिशाः ईश्वरी हंसोधारा स्वागभक्तेश्यं मनसत्तां वायोधिं भासत्यमदेवः पशूनारुपन्यस्मयस्य धार्यः रक्तमेन कृता धूपां मयि सम्भवगर्तमा इयं भासेन गणे भाद्रं वत्तभारणि
आभ्रन्निशक्नाशक्नेवसमेगृहे विशदेवासरक्तस्यं भासयमेगृहे आत्रां दुष्करणे भक्तिं विह्वलां वर्तभारिणे चन्द्राहरणीं लक्ष्मीं धारवेदो ममावः आत्रां दुष्करणे भक्तिं सुवर्णां हेममालिनी सूर्यां नवीं लक्ष्मीं धारवेदो ममावः आमहावदारवेदो लक्ष्मीवल्लभधारिणे यस्यां हिरण्यं प्रबोधं कावधरास्वाः सिद्धेदं गुरुधायः भक्तात्मिके भक्तिभक्तहस्ते भक्ताहरे भक्ततलाजलाक्षे विश्वात्मिके विष्णुमहादेवे भक्तादवस्तुनिरञ्जनत्वा ते धारस्यहारव्यायस्य पूजा नक्षत्रधार यमदानां महदत्तवाजत्वन्ति सत्या चन्द्राविद्योन ॐ महावीरवक्रे विष्णुभक्ति श्रीमः अन्ना लक्ष्मी प्रचोदयात् ॐ महावीरवक्रे विष्णुभक्ति श्रीमः अन्ना लक्ष्मी प्रचोदयात् मेदिनी धैर्ये वसन्तराभ्यां पशुराधैर्ये भाषवीः ब्रह्मवत्सला प्रभोक्तां स्वधर्मणः देवी हिरण्यगर्भिणी देवी प्रचोदयैः वसनेन सत्याजननी शिवा अमृतवदेवतावना देवी मन्त्रिः महादरणे महादरष्टां सिंहसिंहयज्ञे विधेहिनीः इन्द्रमन्त्रीं भाजितवर्गः भाजितमन्त्रीं धाराय सत्यं गौरीमेदिनी गौरीदत्तङ्घाय पुष्पवत्नीं देवी माधवी माधवप्रियः लक्ष्मीप्रियभगिं देवी नमाम्यक्षुरवल्लभा ॐ धनाधराय भक्तने सर्वशस्त्रे धीमः तन्नोधराय प्रचोदयात् ॐ धनुर्धराय भक्तने सर्वशस्त्रे धीमः तन्नोधराय प्रचोदयात् यथाहि विभवति सर्वराजवत्येमयस्वसङ्गभिनामहत्वा दिवानुरामृष्टवत्तरोधा येषामातृगोजा मनोधाः धरस्वधर्वभाः विभवगणन्ध व्यक्ताम्बो दिवो धरणप्रभुजा अस्येषामातृगो विष्णुभक्ति ॐ श्रीभूयस्ते विष्णुभक्ति श्रीमः तन्नो निरातमुदयात् पनीर श्रीभूयस्ते विष्णुभक्ति श्रीमः पनीर तन्नो लीलाप्रचोदयात् ॐ तत्प्रज्ञानाधीमः घालं यज्ञाय भारं यज्ञवरये देवे स्वस्ति नस्तु नः स्वधर्मानसेभ्यः भगवन्तराजदेवहन् तन्नाहत्तु शिवदेः शम्भदस्तुते ॐ शान्तिः यज्ञेन यज्ञमयवन्तदेवाः आनिर्भानि कृतवान्यासन् एकानादं हिमानश्रुन्ते यत्र पूर्वे सात्या सन्ति देवाः वकृष्णोः वरदं वरविभाः सन्ति शिवयाः श्रीमदश्रादं तद्विप्रासः विवन्यवासात्वान् दर्शमे भवे वृद्धमायावनं वरं मर्याः